नमामि शारदाम्। अहमस्मि श्यामान् शुक्ला। अहं केन्द्रीयसंस्कृतविश्वविद्यालये श्रीरघुनाथकीर्तिपरिसरे देवप्रयागे व्याकरणविभागस्य छात्रोऽस्मि। अद्य अहं रमा इत्यत्र द्वितीयविभक्तेः द्विवचने रमे इति रूपं सिद्धं करोमि। तर्हि रूपमस्ति रमे। कर्मगत एकत्वविवक्षायां शुओजस् इति सूत्रेण औप्रत्ययकृते रमा औ इति जाति सवर्णदीर्घे तथा पूर्वसवर्णदीर्घे प्राप्ते। सवर्णदीर्घे प्राप्ते अकः सवर्णदीर्घ इति सूत्रेण पूर्वसवर्णदीर्घे प्राप्ते प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे प्राप्ते। तौ प्रबाध्य ओम आपः इति सूत्रेण आवन्त अंग रमः तस्य परे अवस्थाने सी आदेशे कृते अनुबन्धलोपे रमा ई इति जाते प्रथमयोः पुरुषवर्णः इति सूत्रेण प्रतिप्रसवः इति सूत्रेण पुरुषवर्णे दीर्घे प्राप्ते। पुनः तं प्रबाध्य दीर्घाजसि च इति सूत्रेण पूर्वसवर्णे दीर्घे निषेधे कृते रमा ई स्थिते इति स्थिते। आद्गुणः इति सूत्रेण गुणे प्राप्ते गुणे कृते रमे इति रूपं सिद्धं। तथा बहुवचनम् अपि बहुवचनान्त रमाः इति रूपम् अपि अहं वदामि। कर्मगत बहुत्वविवक्षायां सुओजस् इति सूत्रेण शस् प्रत्यये कृते अनुबन्धलोपे रमा अस् इति जाते स्त्रीत्वकारणात् तस्माच्छसो नः पुंसि इत्यत्र सूत्रं प्रयोगमानः नास्ति। अत्र नत्व तस्माच्छसो नः पुंसि इति सूत्रेण न भवति। तदोपरान्त सकारस्य ऋत्वविसर्गे कृते ससु इति सूत्रेण ऋत्वकृते खरवसानयोर्विसर्जनीय इति सूत्रेण विसर्गे कृते रमाः इति रूपं सिद्धं बहुवचनान्ते अस्ति। नमो नमः। पुनः मिलामः।